विश्वानि देव सवितर्तुरितानि वरासुव यद्भद्रं तन्न आसुव वाक्यकारं वरुर्चिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्रयम् श्रौत्रार्हन्ति क्षणैर्पुण्यैर्महर्षिभिर्हरदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतं पठन्तः स्मः प्रकरणस्यास्य अस्माकं क्रमे ऊनसप्ततितमः पाठः गतपाठः प्रवृत्तः तत्र सर्वादौ तावत् वयं सूत्रं पठितवन्तः आत्ममानेखश्च इति अहं फलकं दर्शयामि फलकं दृश्यते इति चिन्तयामि आं महोदय। आत्ममानेखश्च स्वकर्मके मनने क्षणकं के इति प्रविशन्ति स्वकर्मके मनने वर्तमानात् मन्यतेः सुपिखश् स्यात् चातृणिनिः णिनिः इति अपि प्रत्ययः भवति प्रत्ययद्वयं तत्र भवति इति वयं पठितवन्तः ततः पण्डितमात्मानं मन्यते इति विग्रहे पण्डितं मन्यः इति मन्य इति खषन्तं खिदन्तं भवति अतः अरुर्दुषदजन्तस्य मम्यत्यनेन मुमागमे सति पण्डितं मन्यः इति रूपम् अस्माभिः साधितं ततः पण्डितमानी इति अन्यच्च रूपम् अस्माभिः तत्र महोदय साधितम् क्षम्यताम्, अत्र प्रश्नः अस्ति, पृच्छामि वा? आम् पृच्छतु तत्र पण्डितयोगः मन्या इति अस्ति किल, तत्र मुं कुत्र भवति? मन् पण् इत्यस्य मन् म इति भवति वा? किं जायते तत्र? पण्डितशब्दस्य मुं भवति मन्यः अ, पण्डितशब्दस्य मुं भवति वा? नो चेत् खिदन्तपरे भवति किल? हा खिदन्ते परे खिदन्तपरे तु मन्या इति धातुः अस्ति किल, खिदन्तं दिवादिगणे खिदन्तं मन्य इति शब्दः अस्ति अस्तु, तत्र मुं कुत्र भवति तर्हि? मुं पण्डितशब्दः यः अस्ति हा तस्य भवति तत्रापि मिदजोन्द्यात् परः इति परिभाषया हा पण्डित इत्यत्र तकारोत्तरवर्ती यः अकारः तस्य अन्तावयवः मुं भवति तस्य मु इति अवशिष्यते पण्डित अस्तु। मु मन्य पण्डितं मन्य विभक्तिकार्ये कृते पण्डितं मन्यः इति रूपं ओ इति मन्य इत्यस्मिन् न भवति किल, तर्हि क्लेशः आसीत्। खिदन्तपरे तु खिदन्तं मन्य इति भवति आ, अस्तु, मन्य इति खिदन्तं तु अरुद्दुषजन्तस्य च परनिमित्तम् अस्ति खिदन्ते उत्तरपदे, अस्तु अस्तु, खिदन्ते उत्तरपदे अस्तु, तर्हि तत्र पण्डित इत्यस्यैव मुम्माकः भवति, तस्मात् मन्य इति भवति। अस्तु अस्तु, समीचीनं। हा, एवञ्च णिनि प्रत्यये पक्षे अस्माभिः पण्डितमानी इति रूपं साधितम् अत्र तु मुं न भवति यतः णिनि प्रत्ययः खित् नास्ति मानी इति खिदन्तं नास्ति अतः पण्डितमानी इति ततः पूर्वं पठितं खित्यनव्ययस्य इति सूत्रं तदपि स्मारितं तत्र आत्मानं कालिं मन्यते इति कालिं मन्य खित्यनव्ययस्य काली इत्यत्र दीर्घस्य ईकारस्य ह्रस्वः भवति इति तत्र उक्तम् उमागमः च अरुर्दिषदजन्तस्य मुम् इत्यनेन एव भवति इति च तत्र अस्माभिः दृष्टम् ततः
इजन्तात् एकाचः अभ्यासस्य च अग्रिमं सूत्रम् अस्माभिः पठितम् इच एकाचों प्रत्ययवच्च। इच इच एकाचों प्रत्ययवच्च इत्यस्य सूत्रस्य अर्थः दृष्टः। इजन्तात् एकाचः नाम तादृशः शब्दः यः इजन्तः भवति एकाच् भवति तस्य अम् इति भवति स च स्वाद्यंवत् खिदन्ते परे। स च स्वादि प्रत्ययः यः अम् भवति तद्वत् भवति कदा यदा खिदन्तः कश्चन प्रत्ययः परतः भवति तदा इति तत्र उक्तम्। अम्बतकरणस्य भावः तु प्रयोजनं तु तत्र औतोंशसोः इत्यस्य प्रवृत्तिः यथा स्यात् तेन गां मन्यः स्त्रियं मन्यः स्त्रीं मन्यः वांशसोः इत्यस्य च प्रवृत्त्या एतानि रूपाणि यथा सिद्धानि स्युः तदर्थम् अं भावः अपि तत्र कृतः। तदनन्तरम् आत्मानं नरं मन्यः इति नरं मन्यः नरं मन्यते इति अर्थे नरं मन्यः इति रूपं साधितम्। आत्मानं भुवं मन्यते इति अर्थे तत्र भुवं मन्यः इति रूपं साधितम्। ततः श्रियम् आत्मानं मन्यते इत्यर्थे श्रीमन्यं कुलम् इति अत्र विचारः जायमानः आसीत् अस्माभिः। अत्र लौकिकविग्रहः कृतः श्रियम् आत्मानं मन्यते। अलौकिकविग्रहे तु श्री अं मन् इति स्थिते मन धातोः खश् तत्र कृतः श्यन् कृतः मन्य इति साधितम्। अमः तत्र लुक् च तत्र कृतः अपि च तत्र यद्यपि श्री इति शब्दः एकाचपि अस्ति इजन्तः अपि अस्ति तथापि अत्र मुमागमः न भवति। तत् भाष्यकारवचनसामर्थ्यादेव तत्र उक्तं भाष्यकारवचनात् श्रीशब्दस्य नाम खिदन्तशब्दः यदा परतः भवति ह्रस्वः भवति इति एकं कार्यं। नाम श्री इत्यत्र यः दीर्घः ईकारः अस्ति तस्य स्थाने ह्रस्वः इकारः जायते। अपि च मुममोः अभावः नाम प्रकृते मुमागमः न भवति। केन अरुर्दुषदन्तस्य मुम् इत्यनेन न भवति। अपि च तत्र इच एकाचों प्रत्ययवच्च इत्यनेन अमागमः अपि न भवति। यथा अस्माभिः प्राक्तनरूपेषु अमागमः तत्र कृतः। यथा तत्र स्त्रियं मन्यः इत्यत्र अमागमः कृतः। गां मन्यः इत्यत्र अमागमः कृतः। नाम श्री मन्य इति स्थिते सर्वाणि निमित्तानि यानि अपेक्षितानि भवन्ति तानि सन्ति। कस्य कृते अपेक्षितानि भवन्ति? इच एकाचों प्रत्ययवच्चति सूत्रस्य कृते सर्वाणि यानि निमित्तानि अपेक्षितानि सन्ति तानि सर्वाणि अपि अत्र यानि अपेक्षितानि भवन्ति तानि सर्वाणि अपि अत्र सन्ति। परन्तु भाष्यप्रयोगसामर्थ्यात् प्रकृते मुमागमः अपि न भवति। मुमागमस्यापि सर्वाणि निमित्तानि सन्ति अर्धदुषदन्तस्य मुम् इति परन्तु मुमागमोऽपि न भवति। तत्र अम् इति आगमः अपि न भवति। ह्रस्वः तु ह्रस्वः चापि भाष्यकारप्रयोगसामर्थ्यात् एव भवति इति तत्र विचारः क्रियमाणः आसीत् मन्यः। एषः ऊनसप्ततितमः पाठः आसीत्। गतपाठे किञ्चित् स्पष्टता नासीत् अतः अधुना किञ्चित् उक्तवान् तद्विषये। तर्हि किं वदन्ति भवन्तः? अस्तु महोदय तस्मिन् विषये द्वितीयसूत्रस्य विषये ईषत् पठनीयमस्ति। एकवारं तत्र पुनः श्रोष्यामि। प्रथमसूत्रं तु पठितवती अस्तु, द्वितीयसूत्रं कापि शङ्का अथवा जिज्ञासा स्यात् अस्ति चेत् अग्रिमकक्षायां पृच्छन्तु, पृच्छामि। अस्तु अवश्यं वदिष्यामि। तत्र वस्तुतः अत्र इतोपि कश्चन विचारः अस्ति परन्तु भवतां प्रश्नानुसारं तं विचारं वदिष्यामि। यः विचारः मूले नोक्तः अस्ति व्याख्यासु अस्ति। अतः यदि पश्चात् भवताम् इतोपि अधिकं ज्ञातुम् इच्छा भविष्यति अहं वदिष्यामि। अतः एकवारं पश्यन्तु, चिन्तनं कुर्वन्तु। अस्तु मन्यः। तर्हि अधुना अस्माकं क्रमे सप्ततितमस्य पाठस्य आरम्भः भवति पूर्वदन्तप्रकरणस्य। अधिकारसूत्रम् अग्रे किञ्चन अधुना पठ्यते तदस्ति भूते इति। तत्र भूते इति शब्दे सप्तमी विभक्तिः अस्ति एकवचनं च अस्ति।
तत्रुच्यते अधिकारोऽयं नाम एषः अधिकारः अस्ति अधिकारसूत्रमिदं वर्तते अ, एषः अधिकारः इतः आरभ्य अष्टाध्याय्यां तत्र वर्तमाने लट् इति सूत्रं यत्र वर्तते ततः पूर्वं पूर्वम् एषः अधिकारः अस्ति तृतीयाध्यायस्य द्वितीयपादे चतुरशीतितमम् एतत् सूत्रं भवति तस्मिन्नेव अधिकारे नाम तस्मिन्नेव पादे वर्तमाने लट् इति सूत्रमपि वयं द्रष्टुं शक्नुमः पश्यन्तु अ, एक द्व द्वा द्वा त्रयोविंशत्युत्तरशततमं सूत्रं तत्र वर्तते तर्हि चतुरशीतितमं सूत्रं पश्यन्तु अत्र अस्ति अत्र भूते इतः आरभ्य अग्रे सूत्रैः ये प्रत्ययाः उच्यन्ते ते प्रत्ययाः भूतकालार्थे भवन्ति भूतः नाम कालस्य एकः प्रकारः यः वर्तमानः नास्ति न च भविष्यत् अस्ति सः भूतः भवति भूतकालः भवति इति अतः इत अग्रे तथा सर्वं वक्ष्यते समीचीनम् इदानीं वयं प्रकृतम् अनुसरामः तत्र अ, पश्यन्तु अधिकारः ज्ञातः कुत्र यावत् एषः भूताधिकारः अस्ति इत्यपि ज्ञातम् इदानीं सूत्रं पठामः साक्षात् अग्रिममेव सूत्रम् अस्ति अष्टाध्याय्यामपि करणे यजः इति तत्र करणे इति सप्तम्यन्तं भवति यजः इति पञ्चम्यन्तं भवति धातोः प्रत्ययः परश्च एते अधिकाराः अनुवर्तन्ते किञ्च भूते इति सद्यः पठितः अधिकारः अपि अत्र सम्बद्धः भवति सुपजातौणिनिस्ताच्छील्येत्यस्मात् सूत्रात् ऋणिनिः इति अनुवर्तते अतः सूत्रार्थः उच्यते करणे उपपदे न? करणं करणभूतं यदा उपपदं भवति एषा उपपदसप्तमी अस्ति करणे अतः उपपदमतिङ्गित्यनेन करणे उपपदे इति अर्थः लभ्यते भूतार्थ यजेः नाम भूतार्थे प्रयुज्यते यदा यज धातुः नाम भूतार्थविवक्षायां भूतार्थवृत्तिः यः यज धातुः अथवा भूतकालकथनाय यदा यज धातोः प्रयोगः क्रियते भूतकालिकक्रियां कथयितुं यदा यज धातोः प्रयोगं कुर्मः तदा तस्मात् यजेः णिनिः स्यात् कर्तरि णिनि इति प्रत्ययः भवति कर्तुः अर्थे इति तत्र उच्यते कुतः कर्तरि कृत् इत्युक्तत्वात् कर्तरि नाम अर्थः कर्ता इत्येव भविष्यति परन्तु इतः अग्रे विद्यमानेषु सूत्रेषु अ, कालार्थः अपि एकः युक्तः भविष्यति अथवा प्रत्ययेषु कालार्थः अपि एकः युक्तः भविष्यति अ, सः भूतकालः प्रधानः कर्तृर्थः तु भविष्यत्येव परन्तु कालार्थोऽपि अत्र कश्चन युक्तः भविष्यति तर्हि तत्र उदाहरणमस्ति सोमेन इष्टवान् इति सोमयाजी इति सोमेन नाम तत्र वैदिकयागेषु सोमयागेषु सोमाख्यः कश्चन औषधिः भवति तेन यागः क्रियते इष्टवान् नाम यागं कृतवान् यजधातोः क्तवतु प्रत्ययान्तं रूपं भवति इष्टवान् क्तवतु च प्रत्ययः भूतकालार्थे भवति इति च वयं जानीमः ईश इच्छायाम् अस्ति यः धातुः तस्यापि इष्टवान् इत्येव रूपं भवति परन्तु अत्र सः नास्ति अत्र यज धातुः अस्ति सम्प्रसारणादिकं कृत्वा जकारस्य षत्वादिकं कृत्वा इष्टवान् इति यज धातोः एव क्तवतु प्रत्ययान्तमिदं रूपं भवति तर्हि सोमटा यज णिनि एवं स्थिते सुप्लुक् सोम यज णिनिः णिनेः इन् अवशिष्यते सोम यज इम् अत उपधायाः इत्यनेन उपधावृत्तिः भवति सोम याजि सोमयाजिन्
तदा सोमयाजी सोमयाजिनौ सोमयाजिनः इत्यादीनि उदाहरणानि अत्र रूपाणि भवन्ति। एतदेकम् उदाहरणम्। अग्निष्टोमेन यजते इति अग्निष्टोमयाजी इति न यजते इति न क्षन्तव्यः। अग्निष्टोमेन इष्टवान् नाम यागं कृतवान् इति। अग्निष्टोमाख्यम् अग्निष्टोमाख्यः यः विधिः अस्ति यागस्य तेन विधिना यागं कृतवान् इति। अतः अग्निष्टोमः अत्र करणम् अस्ति। यागक्रियायाम् अग्निष्टोमः करणम् अस्ति। यथा गते उदाहरणे यागक्रियायां सोमः करणम् अस्ति। अत एव तत्र तृतीया भवति। रूपसिद्धिः तु सर्वापि सोमयाजी इति वदेव भवति। अग्निष्टोमयाजी तत्र बहवः वैदिकाः भवन्ति। विशेषतः उत्तरे तु अल्पतया श्रूयते, दक्षिणे तथा श्रूयते। दक्षिणे तत्र नाम्नः पुरतः पिते ब्राह्मणः सोमयाजी इति स्थापयन्ति। अस्माकम् एकः आचार्यः विश्वविद्यालये आसीत् आन्ध्रदेशात्। तस्य नाम्नः अन्ते सोमयाजुलु इति किमपि सः योजयति स्म। सः प्रतिदिनं यागं करोति स्म, अपि च सोमयागसम्बद्धः सः ब्राह्मणः आसीत्। अस्तु, नाम वैदिकपरम्परा एषा। किं मन्यः एषः विषयः स्पष्टः? तत्र निनि एव भवति, कित् न भवति किल, तत्र निनि एव भवति इति उक्तं किल। किं न भवति? कित् वा? कष् कष् क्षम्यतां, खश् कष् खश् न भवति, खश् न। कष् कष् तत्र अनुवृत्त्या न आगच्छति किल। नैव तस्य प्रसङ्गः सम्पन्नः। ओ एवं वा। अस्तु अस्तु अस्तु। अस्ति। अपि च भूतकालार्थे भवति। आ, एतत् भूतकाले इत्युक्ते तत्र सोमयाजी इत्यनेन भूतकालः कथं ज्ञायते तत्र। प्रसङ्गानुरोधेन अथवा प्रयोगानुरोधेन अथवा व्याकरणेन। आ, तत् परन्तु तत्र भूतकाले अर्थः कथं न, मम प्रश्नः अस्ति, भूते इत्यस्य आवश्यकता का अस्ति, भूतेपि नास्ति तदपि यतोहि यतोहि सोमयाजी इत्यादयः प्रयोगाः ये सन्ति तत्र कर्तृर्थः तु अस्ति एव प्रत्ययस्य, सः तु अस्ति एव, परन्तु कालदृष्ट्यापि तत्र विशेषः अर्थः अपेक्षितः, सः भूतकालः एव। सोमयाजी इति श्रवणेनैव तत्र बुद्धौ स्पष्टता भवति यत् एषः सोमेन इष्टवान्, सोमेन यागं कृतवान् अस्ति, अतः एषः सोमयाजी अस्ति। ओ एवं वा। अस्तु यदि अस्तु। तत्र सोमेन यागं न कृतवान् परन्तु कुर्वन् अस्ति, तर्हि तत्र भिन्नः प्रत्ययः कश्चन आगमिष्यति। तृच् वा अणुल् वा सोमयाजकः इति वा तथा तत्र वक्तव्यं भविष्यति। सोमयाजी इति श्रवणेनैव तत्र भूतार्थः अवगन्तव्यः यत् एषः सोमेन इष्टवान्, यागं कृतवान् इति अर्थः। अस्तु महोदय, वदतु। तथा अस्ति। अग्निष्टोम याजी इति तत्र करणे नास्ति किल, तत्र करणे एव अस्ति। अग्निष्टोमेन इष्टवान्, हा तत्रापि करणे अस्ति। अस्तु अग्निष्टोमयाजी, अग्निष्टोमः तत्र करणम् अस्ति मन्ये। अस्तु। एवमस्ति। ततः अग्रिमं सूत्रं पश्यामः। कर्मणि हनः इति अस्ति। कर्मणि इति सप्तम्यन्तम् अस्ति, हनः इति पञ्चम्यन्तम् अस्ति। तदेव धातोः प्रत्ययः परश्च भूते, एते अधिकाराः अत्र सम्बद्धाः भवन्ति। सुपिजादोणिनिस्ताच्छील्यत्यतः णिनिः इति अनुवर्तते। सुपि इत्यपि अनुवर्तते। सूत्रस्य अर्थः भवति तत्र कर्मण्युपपदे, नाम उपपदम् अत्र कर्म भवेत्, सुबन्तं च तद्भवेत्, तदा हन धातोः अपि निनि प्रत्ययः भवति इति अर्थः।
भूतकालार्थे च। सम्यक् उदाहरणं दीयते। पितृव्यघाती इति। तर्हि कथं विग्रहः पितृव्यं हतवान्? हम्म? पितृव्यः कः भवति? पितुः भ्राता। पितुः कनिष्ठभ्राता वा ज्येष्ठभ्राता वा सः पितृव्यः भवति। अतः पितृव्यं हतवान् इति विग्रहे पितृव्य इति उपपदे कर्मण्युपपदे हनधातोः णिनि प्रत्ययः भवति। सुब्लुक् भवति पितृव्य हन् इन्। पितृव्य हनिन्। पितृव्य हन् इन् इति स्थिते कुत्वं भवति हकारस्य घकारः भवति हो हन्ते ऋण्येषु। किञ्च उपधः वृद्धिरपि भवति अत उपधाय इत्यनेन। अतः का स्थितिः जायते पितृव्य हात् इन्। तथा एकं सूत्रम् अस्ति तेन हन धातोः तकारस्य घकारः क्रियते हनस्तोचिण्णलोः इति तेन पितृव्यघात् इन् पितृव्यघातिन् इति जायते। ततः विभक्तिकार्ये कृते पितृव्यघाती पितृव्यघातिनौ पितृव्यघातिनः एवं रूपाणि तत्र सिद्धानि भवन्ति। अस्तु अग्रे कथयति। कर्मणि इत्येतत् नाम कर्मणि हनः इत्यत्र कर्मणि इति यदस्ति तत् सहेच इति यावदधिक्रियते नाम अग्रे एकं सूत्रम् अस्माभिः अचिरेण पठिष्यते। सहेच तावत्पर्यन्तम् अस्मात् सूत्रात् तत्र कर्मणि एतस्य अनुवृत्तिः भविष्यति। तर्हि पश्यन्तु सद्य वयं कर्मणि हनः इति पठितवन्तः। अग्रे ब्रह्मभ्रूणगोत्रेषु कुतूहलं छन्ददित्यतः सहेच इति एतावत्पर्यन्तं सूत्रे ये यानि कार्याणि क्रियन्ते ये प्रत्ययाः करिष्यन्ते ते प्रत्ययाः कर्मण्युपपदे सत्येव भविष्यन्ति इति अभिप्रायः मन्यः। स्पष्टं वा मन्यः? तावत्पर्यन्तं कर्मणि णिनि कर्मणि इति एतस्य अधिकारः अस्ति। अस्तु अस्तु पितृव्यघाति तत्र किमपि भवितुम् अर्हति किल मातृघाती अपि आम् आम् आम्। मातरं भवितुमर्हति हतवान् पितरं हतवान् पितृघाती इति भवति वा त्रिघाती अस्तु अस्तु रावणं। परन्तु अस्य आवश्यकसूत्रस्य आवश्यकता किमर्थं तत्र षष्ठी तत्पुरुषसमासेन सिद्ध्यति किल तत्र तर्हि पितृव्यस्य घाति इति वक्तुं स्यात्। तर्हि घाति इति शब्दः हम्म, स्वातन्त्र्येण निर्मातव्यः स्यात् सः च न भवति असाधु प्रयोगः। अस्तु हतवान् इत्यर्थे घाति इति हम्म, वाङ्मये प्रयोगः एव नास्ति। अतः एवम्। तस्य अनुशासनमपि न कृतं नाम घाति इति पृथक्तया निर्माणाय सूत्रमपि न कृतं। अस्मिन् परन्तु उपपदे सति एव परन्तु भवति घाति इति हम्म, समासे श्रूयते कस्मिंश्चित् उपपदे सति श्रूयते। अतः तत्र एषा उपपदकल्पना क्रियते। अन्यथा यदि घाति इति पृथक्तया शब्दः स्यात् तर्हि तु क्लेशः एव नास्ति। पितृव्यस्य घाति इति षष्ठी तत्पुरुषं कुर्मः परन्तु तथा अनिष्टम्। यतः षष्ठी तत्पुरुषः यदि करणीयः तर्हि पृथक्तया आदौ एव द्वौ शब्दौ अथवा द्वे पदे सिद्धे स्याताम् अतः राज्ञः पुरुषः। तत्र पुरुषः तु साध्यते राज्ञः अपि साध्यते। तद्वत् प्रकृते घाति इति पृथक्तया न भवति। कुत्रापि घाति इति प्रयोगः बहुद्भिः न श्रुतः स्यात् पृथक्तया यथा पुरुषः राज्ञः इति श्रुतः स्यात्। अतः सर्वापि एषा विचिन्त्य उपपदसमासकल्पना क्रियते प्रयोगानुसारेण। तत्रापि कर्मणि उपपदे एव न तत्र तु अ, पूर्वं तु करणम् आसीत् अधुना तु कर्म कर्मणि इति कर्म कर्म उपपदम्। भवति किल पितृव्यं हतवान् इति आम् आम् आम्। अस्तु अस्तु पितृव्यं घाति हतवान् तत्र कर्मणि इत्येतत् अस्तु अस्तु महोदय खलु अग्रिमं सूत्रं पठामः।
तस्य उदाहरणानि पश्यामः अग्रे। आम् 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 आम्। विचारम् अग्रिमपाठे रक्ष्यामः। ब्रह्मभ्रूणवृत्रेषु क्विपु इत्यस्ति। ब्रह्मभ्रूणवृत्रेषु इति सप्तम्यन्तम् अस्ति, बहुवचनान्तं क्विप् इति प्रथमान्तं भवति। ब्रह्म च भ्रूणश्च वृत्रश्च ब्रह्मभ्रूणवृत्राः तेषु ब्रह्मभ्रूणवृत्रेषु इति इतरेतरयोगद्वन्द्वः अत्र अस्ति मन्यः। क्विप् इति प्रथमान्तम् अस्ति। कर्मणि हनः तु अग्रे सम्बध्यते इत्युक्तमेव खलु। अपि च धातोः प्रत्ययः परश्चैते अधिकारः, किञ्च भूते इत्यपि अधिकारः स्मर्तव्यः। तथा सूत्रार्थः उच्यते एषु कर्मसूपपदेषु, नाम ब्रह्मन् भ्रूण वृत्र इति इमानि कर्मभूतानि स्युः उपपदरूपाणि च। अस्तु, तदा किं भवति? हन्ते हन धातोः भूते क्विप् स्यात्, भूतार्थे क्विप् इति प्रत्ययो भवति इति भावः। ततः ब्रह्महा ब्रह्महन्ति एवं विग्रहः अत्र भवति। न हन्ति क्षन्तव्य, ब्रह्म हतवान्, हननं कृतवान्। तत्र ब्रह्मन् शब्दः अस्ति, ब्रह्मन् अम् हन् क्विप्, क्विपः सर्वलोपः भवति इति वयं जानीमः मन्यः। ततः सुलुक् इत्यादिकं कृत्वा ब्रह्मन् एतस्य नकारस्यापि लोपः भवति। केन? न लोपः प्रातिपदिकान्तस्य इत्यनेन। ब्रह्महन् इति शब्दः अत्र लभ्यते इति प्रातिपदिकं जायते। ततः यथा राजन् एतस्मात् राजा इति भवति, प्रातिपदिककार्यं कृत्वा उपधादीर्घादिकं न लोपादिकं सुलोपादिकं च कृत्वा तद्वत् ब्रह्म हा इति रूपं भवति। यथा राजन् इतिवत् ब्रह्महन् इति नान्तं प्रातिपदिकम् अस्माकं सविधे भवति। ब्रह्मः ब्रह्महणु ब्रह्महणः इत्यादीनि रूपाणि अत्र भवन्ति इति भावः। एतदेकं रूपं साधितं चेत् भ्रूणः इत्यपि सिद्ध्यति। भ्रूणं हन्ति इति भ्रूणः, गर्भः भ्रूणः इत्युच्यते। वृत्रं हन्ति इति वृत्रः। तर्हि तादृशाः पूर्वमपि आसन् ये भ्रूणहननं कुर्वन्ति स्म, राक्षसाः। वृत्रः नाम असुरः एकः, तो मेघः अपि उच्यते। मेघं हन्ति इति वृत्रं हन्ति इति वृत्रः इति। तत्र निनि प्रत्ययः न भवति न महोदय, तत्र तु पूर्वं जातं तदेव स्थगितं वा? पितृव्यघाती इति अस्ति किल आम् तत्र? आम्, न न, आ, तत् विशेषविधानेन। ब्रह्मः घाती इति न भवति वा इति, न ब्रह्मः इति न अस्ति। न न, क्विपः विशेषविधानेन णिनिः अत्र नागच्छति। अस्तु अस्तु, हा तदेव पश्यन्ति अस्मि, हा क्विक् विधानं जायते। अस्तु, एवं नान्य। अग्रे पठामः। अग्रिमकक्षायां पठामः वा महोदय? अस्तु तर्हि अद्य तावत् पर्याप्तम्। अत्र कश्चन सिद्धान्तः अपि अस्ति, तस्य हा, सिद्धान्तस्य चर्चाम् अग्रे करिष्यामः। अस्तु, कश्चन प्रश्नः चेत् वयं पृच्छामः प्रश्नम्, अन्यथा मङ्गलं कुर्मः। ॐ विश्वानि देवसवितर्तुरितानपरासुव यद्भद्रं तन्न आसुव श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो ऋषिभ्यो मुनिभ्यो वृद्भ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वग्रन्थप्रकरणस्यास्य एषः सप्ततितमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः नमो नमः। शुभदिनम्। धन्यवादः महोदय, शुभदिनम्।